ओम श्री गणेशाय नमः। ओम श्री गुरुवे नमः। ओम नमः शिवाय। श्री शिव सहस्रनाम स्तोत्रम लिंग पुराणांतर्गतम। ओम भवः शिवो हरो रुद्रः पुरुषः पद्मलोचनः अर्थितव्यः सदाचारः सर्वशंभुर्महेश्वरः ईश्वरः स्थाणुरीशानः सहस्राक्षः सहस्रपात् वरीयान् वरदो वन्द्यः शङ्करः परमेश्वरः गंगाधरः शूलधरः परार्थैकप्रयोजनः सर्वज्ञः सर्वदेवादिगिरिधन्वा जटाधरः चन्द्रापीडश्चन्द्रमौलिर्विद्वान् विश्वामरेश्वरः वेदान्तसारसन्दोहः कपाली नीललोहितः ध्यानाधारो परिच्छेद्यो गौरीभर्ता गणेश्वरः अष्टमूर्तिर्विश्वमूर्तिस्त्रिवर्गः स्वर्गसाधनः ज्ञानगम्यो दृढप्रज्ञो देवदेवस्त्रिलोचनः वामदेवो महादेवः पाण्डुः परिदृढो दृढः विश्वरूपो विरूपाक्षो वागीशः शुचिरन्तरः सर्वप्राणयसंवादी वृषाङ्को वृषवाहनः ईशः पिनाकी खट्वांगी चित्रवेशश्चिरन्तनः तमोहरो महायोगी गोप्ता ब्रह्मांगहृजजटी कालकालः कृत्तिवासाः सुभगः प्रणवात्मकः उन्मत्तवेशश्चक्षुष्यो दुर्वासाः स्मरशासनः दृढायुधः स्कन्दगुरुः परमेष्ठिपरायणः अनादिमध्यनिधनो गिरीशो गिरिबान्धवः कुबेरबन्धुः श्रीकण्ठो लोकवर्णोत्तमोत्तमः सामान्यदेवः कोदण्डी नीलकण्ठः परश्वधी विशालाक्षो मृगव्याधः सुरेशः सूर्यतापनः धर्मकर्माक्षमः क्षेत्रं भगवान् भगनेत्रभित् उग्रः पशुपतिस्तार्क्ष्य प्रियभक्तः प्रियं वदः दाता दयाकरो दक्षः कपर्दिकां शासनः शमशाननिलयः सूक्ष्मः शमशानस्थो महेश्वरः महेश्वरः लोककर्ता भूतपतिर्महाकर्ता महौषधी उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः नीतिः सुनीतिः शुद्धात्मा सोमः सोमरतः सुखी सोमपो अमृतपः सोमो महानीतिर्महामतिः अजातशत्रुरालोकः संभाव्यो हव्यभावनः लोककारो वेदकारः सूत्रकारः सनातनः महर्षिः कपिलाचार्यो विश्वदीप्तिस्त्रिलोचनः पिनाकपाणिर्भूदेवः स्वस्तिदः स्वस्तिकृत्सदा त्रिधामा सौभगः शर्वः सर्वज्ञः सर्वगोचरः ब्रह्मधृग् विश्वसृक् स्वर्गः
कर्णिकारः प्रियः कविः शाखो विशाखो गोशाखः शिवो नैकः क्रतुः समः गंगाप्लवोदको भावः सकलस्थपतिस्थिरः सकलः स्थपतिः स्थिरः विजितात्मा विधेयात्मा भूतभावन सारथिः सगणो गणकार्यश्च सुकीर्तिश्छिन्न संशयः कामदेवः कामपालो भस्मोद्धूलितविग्रहः भस्म प्रियो भस्मशायी कामी कान्तः कृतागमः समायुक्तो निवृतात्मा धर्मयुक्तः सदाशिवः चतुर्मुखश्चतुर्बाहुर्दुरावासो दुरासदः दुर्गमो दुर्लभो दुर्गः सर्वायुद्धविशारदः अध्यात्मयोगनिलयः सुतन्तुस्तन्तुवर्धनः शुभांगो लोकसारंगो जगदीशो अमृताशनः भस्म शुद्धिकरो मेरुरोजस्वी शुद्ध विग्रहः हिरण्यरेतास्तरणिर्मरीचिर्महिमालयः महाह्रदो महागर्भः सिद्ध वृन्दारवन्दितः व्याघ्रचर्मधरो व्याली महाभूतो महानिधिः अमृतांगो अमृतवपुः पंचयज्ञः प्रभञ्जनः पंचविंशतितत्त्वज्ञः पारिजातः परावरः सुलभः सुव्रतः शूरो वाङ्मयकनिधिर्निधिः वर्णाश्रम गुरुर्वर्णी शत्रुजित शत्रु शत्रुजित शत्रुतापनः आश्रमः क्षपणः क्षामो ज्ञानवान चलाचलः प्रमाणभूतो दुर्गेयः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो गुणराशिर्गुणाकरः अनन्तदृष्टिर् आनन्दो दण्डो दमयिता दमः अभिवाद्यो महाचार्यो विश्वकर्मा विशारदः वीतरागो विनीतात्मा तपस्वी भूतभावनः उन्मत्तवेषः प्रच्छन्नो जितकामो जितप्रियः उन्मत्तवेषः प्रच्छन्नो जितकामो जितप्रियः कल्याण प्रकृतिः कल्पः सर्वलोक प्रजापतिः तपस्वी तारको धीमान् प्रधानः प्रभुरव्ययः लोकपालो अन्तर्हितात्मा कल्यादिः कमलेक्षणः वेदशास्त्रार्थतत्त्वज्ञो नियमो नियमाश्रयः चन्द्रः सूर्यः शनिः केतुर्विरामो विद्रुमच छविः भक्तिगम्यः परं ब्रह्म मृग बाणार्पणो अनघः अद्रिराजालयः कान्तः परमात्मा जगद्गुरुः सर्वकर्माचलस्त्वष्टा माङ्गल्यो मङ्गलावृतः महातपा दीर्घतपाः स्थविष्ठः स्थविरो ध्रुवः अहः संवत्सरो व्याप्तिः प्रमाणं परमं तपः संवत्सर करो मंत्रः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः स्निग्धो महारेता महाबलः योगी योग्यो महारेताः सिद्धः सर्वादिरग्निदः वसुर्वसुमनाः सत्यः सर्वपापहरो हरः
अमृतः शाश्वतः शान्तो बाणहस्तः प्रतापवान् कमण्डलुधरो धन्वी वेदांगो वेदविन्मुनिः भ्राजिष्णुर्भोजनं भोक्ता लोकनेता दुराधरः अतीन्द्रियो महामायः सर्वावासश्चतुष्पथः कालयोगी महानादो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो भूतचारी पुरन्दरः निशाचरः प्रेतचारी महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् सर्वहार्यमितो गतिः बहुश्रुतो बहुमयो नियतात्मा भवोद्भवः ओजस्तेजो द्युतिकरो नर्तकः सर्वकामकः नृत्यप्रियो नृत्यः प्रकाशात्मा प्रतापनः बुद्धः स्पष्टाक्षरो मन्त्रः सन्मानः सारसम्प्लवः युगादिकृद् युगावर्तो गम्भीरो वृषवाहनः इष्टो विशिष्टः शिष्टेष्टः शर्भः शर्भो धनुः अपां निधिरधिष्ठानं विजयो जयकालवित् अपां निधिरधिष्ठानं विजयो जयकालवित् प्रतिष्ठितः प्रमाणज्ञो हिरण्यकवचो हरिः विरोचनः सुरगणो विद्येशो विबुधाश्रयः बालरूपो बलोन्माथि विवर्तो गहनो गुरुः करणं कारणं कर्ता सर्वबन्धविमोचनः विद्वत्तमो वीतभयो विश्वभर्ता निशाकरः व्यवसायो व्यवस्थानः अस्थानदो जगदादिजः दुन्दुभो ललितो विश्वो भवात्मा आत्मनि संस्थितः भवात्मा आत्मनि संस्थितः वीरेश्वरो वीरभद्रो वीरहा वीरभृद् विराट् वीरचूडामणिर्वेत्ता तीव्रनादो नदीधरः आज्ञाधारस्त्रिशूली च शिपिविष्टः शिवालयः वालखिल्यो महाचापस्तिग्मांशुरनिधिरव्ययः अभिरामः सुशर्णः सुब्रह्मण्यः सुधापतिः मघवा कौशिको गोमान् विश्रामः सर्वशासनः ललाटाक्षो विश्वदेहः सारः संसारचक्रभृत् अमोघदण्डी मध्यस्थो हिरण्यो ब्रह्मवर्चसी परमार्थः परमयः शम्बरो व्याघ्रकोऽनलः रुचिरवररुचिर्वन्द्यो वाचस्पतिरहरपतिः रविर्विरोचनः स्कन्दः शास्ता वैवस्वतो जनः युक्तिरुन्नतकीर्तिश्च शान्तरागः पराजयः कैलासपतिः कामारिः सवितारविलोचनः विद्वत्तमो वीतभयो विश्वहर्ता निवारितः नित्यो नियतकल्याणः पुण्यश्रवणकीर्तनः दूरश्रवा विश्वसहो ध्येयो दुःस्वप्ननाशनः उत्तारको दुष्कृतिहा दुर्धर्षो दुःसहो अभयः अनादिर्भूर्भुवो लक्ष्मीः किरीटी त्रिदशाधिपः विश्वगोप्ता विश्वभर्ता सुधीरो रुचिराङ्गदः जननो जनजन्मादिः प्रीतिमान् नीतिमान्नयः
विशिष्टः काश्यपो भानुर्भीमो भीमपराक्रमः प्रणवः सत्पथाचारो महाकायो महाधनुः जन्माधिपो महादेवः सकलागमपारगः तत्त्वातत्त्वविवेकात्मा विभूष्णुर्भूतिभूषणः ऋषिर्ब्राह्मणविज्जिष्णुर्जन्ममृत्युजरातिगः यज्ञो यज्ञपतिर्यज्वा यज्ञान्तो अमोघविक्रमः महेन्द्रो दुर्भरः सेनी यज्ञाङ्गो यज्ञवाहनः पञ्चब्रह्म समुत्पत्तिर्विश्वेशो विमलोदयः आत्मयोनिरनाद्यन्तो षड्विंशतिसप्तलोकधृक् गायत्रीवल्लभः प्रांशुर्विश्वावासः प्रभाकरः शिशुर्गिरिरतः सम्राट् सुषेणः सुरशत्रुहा अमोघो अरिष्टमथनो मुकुन्दो विगतज्वरः शिशुर्गिरिरतः सम्राट् सुषेणः सुरशत्रुहा अमोघो अरिष्टमथनो मुकुन्दो विगतज्वरः स्वयं ज्योतिरनुज्योतिरात्मज्योतिरचञ्चलः पिङ्गलः कपिलः शंश्रुः शास्त्रनेत्रस्त्रयीतनुः ज्ञानस्कन्धो महाज्ञानी निरुत्पत्तिरुपप्लवः भगो विवस्वान् आदित्यो योगाचार्यो बृहस्पतिः उदारकीर्तिरुद्योगी सद्योगी सदसन्मयः नक्षत्रमाली राकेशः साधिष्ठानः षडाश्रयः पवित्रपाणिः पापारिर्मणिपुरो मनोगतिः हृत्पुण्डरीकम् आसीनः शुक्लः शान्तो वृषाकपिः विष्णुर्ग्रहपतिः कृष्णः समर्थो अनर्थनाशनः अधर्मशत्रुरक्षयः पुरुहूतः पुरुष्टुतः ब्रह्मगर्भो बृहद्गर्भो धर्मधेनुर्धनागमः जगद्धितैषिस्सुगतः जगद्धितैषिस्सुगतः कुमारः कुशलागमः हिरण्यवर्णो ज्योतिष्मान् नानाभूतधरो ध्वनिः अरोगो नियमाध्यक्षो विश्वामित्रो द्विजोत्तमः बृहज्ज्योतिः सुधामा च महाज्योतिरनुत्तमः मातामहो मातरिश्वानभस्वान् नागहारधृक् पुलस्त्यः पुलहो अगस्त्यो जातुकर्ण्यः पराशरः निरावरणधर्मज्ञो विरिञ्चो विष्टरश्रवाः आत्मभूरनिरुद्धो अत्रिः ज्ञानमूर्तिर्महायशाः लोकचूडामणिर्वीरश्चण्डसत्यपराक्रमः व्यालकल्पो महावृक्षः कलाधरः अलङ्कारिष्णुस्त्वचलो रोचिष्णुर्विक्रमोत्तमः आशु शब्दपतिर्वेगी प्लवनः शिखी सारथिः असंसृष्टो अतिथिः शक्रः प्रमाथि पापनाशनः वसुश्रवाः कव्यवाहः प्रतप्तो विश्वभोजनः जर्यो जराधीशमनो लोहितश्च तनूनपात् पृषदश्वो नभो योनिः सुप्रतीकस्तमिस्रहा निदाघस्तपनो मेघः
पक्षः परपुरञ्जयः मुखानिलः सुनिष्पन्नः सुरभिः शिशिरात्मकः वसन्तो माधवो ग्रीष्मो नभस्यो बीजवाहनः अंगिरा मुनिरात्रेयो विमलो विश्ववाहनः पावनः पुरोजितशक्रस् पावनः पुरोजितशक्रस्त्रिविद्यो नरवाहनः मनोबुद्धिरहङ्कारः क्षेत्रज्ञः क्षेत्रपालकः तेजोनिधिर्ज्ञाननिधिर्विपाको विघ्नकारकः अधरो अनुत्तरो ज्ञेयो ज्येष्ठो निःश्रेयसालयः शैलो नगस्तनुर्दोहो दानवारिररिन्दमः चारुधीर्जनकश्चारुविशल्यो लोकशल्यकृत चतुर्वेदश्चतुर्भावश्चतुरश्चतुरप्रियः चतुर्वेदः चतुर्भावः चतुरः चतुरप्रियः आम्नायोऽथ समाम्नायस्तीर्थदेवः शिवालयः बहुरूपो महारूपः सर्वरूपश्चराचरः न्यायनिर्वाहको न्यायो न्यायगम्यो निरञ्जनः सहस्रमूर्धा देवेन्द्रः सर्वशस्त्रप्रभञ्जनः मुण्डो विरूपो विकृतो दण्डी दान्तो गुणोत्तमः पिङ्गलाक्षोऽथ हर्यक्षो नीलग्रीवो निरामयः सहस्रबाहुः सर्वेशः शरण्यः सर्वलोकभृत् पद्मासनः परं ज्योतिः परावरफलप्रदः पद्मगर्भो महागर्भो विश्वगर्भो विचक्षणः परावरज्ञो बीजेशः सुमुखः सुमहास्वनः देवासुरगुरुर्देवो देवासुरनमस्कृतः देवासुरमहामात्रो देवासुरमहाश्रयः देवादिदेवो देवर्षिर्देवासुरवरप्रदः देवासुरेश्वरो दिव्यो देवासुरमहेश्वरः सर्वदेवमयो अचिन्त्यो देवतात्मात्मसम्भवः ईड्यो अनीशः सुरव्याघ्रो देवसिंहो दिवाकरः विबुधाग्रवरश्रेष्ठः सर्वदेवोत्तमोत्तमः शिवज्ञानरतः श्रीमान् शिखी श्रीपर्वतप्रियः जयस्तंभो विशिष्टंभो नरसिंहनिपातनः ब्रह्मचारी लोकचारी धर्मचारी धनाधिपः नंदी नंदीश्वरो नग्नो नग्नव्रतधरः शुचिः लिंगाध्यक्षः सुराध्यक्षो युगाध्यक्षो युगावहः स्ववशः सवशः स्वर्गः स्वरः स्वरमयः स्वनः बीजाध्यक्षो बीजकर्ता धनकृद् धर्मवर्धनः दम्भो अदम्भो महादम्भः सर्वभूतमहेश्वरः शमशाननिलयस्तिष्यः सेतुर् अप्रतिमाकृतिः लोकोत्तरस्फुटालोकस्त्रयम्बको नागभूषणः अंधकारिर्मखद्वेषी विष्णुकन्धरपातनः वीतदोषो अक्षयगुणो दक्षारिः पूषा दन्तहृत् धूर्जटिः खण्डपरशुः सकलो निष्कलो अनघः आधारः सकलाधारः
पाण्डुराभो मृडो नटः पूर्णः पुरयिता पुण्यः सुकुमारः सुलोचनः सामगेयः प्रियकरः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो जटिलो जीवितेश्वरः जीवितान्तकरो नित्यो वसुरेता वसुप्रियः सद्गतिः सत्कृतिः सक्तः कालकण्ठः कलाधरः मानी मान्यो महाकालः सद्भूतिः सत्परायणः चंद्र संजीवनः शास्तालोकगूढ़ो अमराधिपः लोकबन्धुर्लोकनाथः कृतज्ञः कृतिभूषणः अनपायक्षरः कान्तः अनपायक्षरः कान्तः सर्वशस्त्रभृतांवरः तेजोमयो द्युतिधरो लोकमायो अग्रणीरअणुः शुचिस्मितः प्रसन्नात्मा दुर्जयो दुरतिक्रमः ज्योतिर्मयो निराकारो जगन्नाथो जलेश्वरः तुम्बविनी महाकायो विशोकः शोकनाशनः त्रिलोकात्मा त्रिलोकेशः शुद्धः शुद्धिरथाक्षजः अव्यक्तलक्षणो व्यक्तो व्यक्ताव्यक्तो विशाम्पतिः वरशीलो वरतुलो मानो मानधनोमयः ब्रह्मा विष्णुः प्रजापालो हंसो हंसगतिर्यमः वेधाधाता विधाता च अत्ताहर्ता चतुर्मुखः कैलासशिखरावासी सर्वावासी सतां गतिः हिरण्यगर्भो हरिणः पुरुषः पूर्वजः पिता भूतालयो भूतपतिर्भूतिदो भुवनेश्वरः संयोगी योगविद ब्रह्मा ब्रह्मण्यो ब्राह्मण प्रियः संयोगी योगविद ब्रह्मा ब्रह्मण्यो ब्राह्मण प्रियः देव प्रियो देवनाथो देवज्ञो देवचिन्तकः विषमाक्षः कलाध्यक्षो वृषांको वृषवर्धनः निर्मदो निरहंकारो निर्मोहो निरुपद्रवः दर्पः दर्पितो दृप्तः सर्वर्तु परिवर्तकः सप्तजिह्वः सहस्रार्चिः स्निग्धः प्रकृतिदक्षिणः भूतभव्यभवन्नाथः प्रभवो भ्रान्तिनाशनः अर्थो अनर्थो महाकोशः परकार्यैकपण्डितः निष्कण्टकः कृतानन्दो निर्व्याजो व्याजमर्दनः सत्त्ववान् सात्विकः सत्यकीर्तिस्तंभ कृतागमः अकम्पितो गुणग्राही नैकात्मा नैककर्म कृत सुप्रीतः सुमुखः सूक्ष्मः सुकरो दक्षिणो अनलः स्कन्धः स्कन्धधरो धूर्यः प्रकटः प्रीतिवर्धनः अपराजितः सर्वसहो विदग्धः सर्ववाहनः अधृतः स्वधृतः साध्यः पूर्तमूर्तिर्यशोधरः वराह शृङ्गधृग्वायुर्बलवान् एकनायकः श्रुतिप्रकाशः श्रुतिमान् एकबन्धुर् अनेकधृक् श्रीवल्लभ शिवारम्भः
शान्तभद्रः समञ्जसः भूषयो भूतिकृद्भूतिर्भूषणो भूतवाहनः अकायो भक्तकायस्थः कालज्ञानी कलावपुः सत्यव्रतमहात्यागी निष्ठा शान्तिपरायणः परार्थवृत्तिर्वरदो विविक्तः श्रुतिसागरः अनिर्विण्णो गुणग्राही कलङ्काङ्कः कलङ्कः स्वभावरुद्रो मध्यस्थः शत्रुघ्नो मध्यनाशकः शिखण्डी कवची शूली चण्डी मुण्डी च कुण्डली मेखली कवची खड्गी मायी संसार सारथिः अमृत्युः सर्वदृक् सिंहस्तेजो राशिर्महामणिः असंख्यो अप्रमेयात्मा वीर्यवान् कार्यकोविदः वेद्यो वेदार्थविद् गोप्ता सर्वाचारो मुनीश्वरः अनुत्तमो दुराधर्षो मधुरः प्रियदर्शनः सुरेशः शरणं सर्वः शब्दब्रह्म सतां गतिः कालभक्षः कलङ्कारिः कङ्कणीकृतवासुकिः महेशवासो महीभर्ता निष्कलङ्को विशृङ्खलः द्युमनिस्तरणिर्धन्यः सिद्धिदः सिद्धिसाधनः निवृत्तः संवृतः शिल्पो व्यूढोरस्को महाभुजः एकज्योतिर्निरातङ्को नरो नारायण प्रियः निर्लेपो निष्प्रपञ्चात्मा निर्व्यग्रो व्यग्रनाशनः स्तव्यस्तव प्रियः स्तोता व्यासमूर्तिरनाकुलः निरवद्य पदोपायो विद्याराशिरविक्रमः प्रशान्तबुद्धिरक्षुद्रः क्षुद्रः नित्यसुन्दरः धैर्याग्रयधुर्यो धातृशः शाकल्यः शर्वरीपतिः परमार्थ गुरुर्दृष्टिर्गुरुराश्रितवत्सलः रसो रसज्ञः सर्वज्ञः सर्वसत्त्वावलम्बनः। ओम नमः शिवाय। इसके बाद इस सहस्त्र नाम की फल श्रुति का भाग प्रारंभ होता है। तो इसके लिए वीडियो का तृतीय भाग देखें। अगर एक बार के पूजा में आप इस सहस्त्र नाम का 3, 5, 7, 11, 21 पाठ करना चाहते हैं तो केवल मुख्य भाग की ही बार बार आवृत्ति करें। यहाँ पर सहस्त्र नाम का जो मुख्य भाग है, जिन श्लोकों में सहस्त्र नाम है, 1008 नाम का पाठ है, वह श्लोक संख्या 27 से प्रारंभ होकर श्लोक संख्या 158 पर समाप्त हो जाता है। तो इन्हीं श्लोकों की बार बार आवृत्ति करनी है। अपने पूजा के समापन होने पर एक बार फल श्रुति का भाग कर लें। सारे जप पाठ आदि भगवान शिव शंकर महादेव को समर्पित कर दें। क्षमा प्रार्थना आदि कर लें। इसकी PDF की फाइल के लिंक वीडियो के नीचे डिस्क्रिप्शन बॉक्स के माध्यम से दे दी गई है, आप वहां से डाउनलोड कर सकते हैं। धन्यवाद। ओम नमः शिवाय। ओम नमः शिवाय। ओम नमः शिवाय।